ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇಂದು ಧನುರ್ಮಾಸದ ಕೊನೆಯ ಗುರುವಾರ ಇವತ್ತು ಅತ್ಯಂತ ಶುಭವಾದ ಶುಭ ಯೋಗ ಹಾಗೂ ಸಾಧ್ಯಯೋಗಗಳ ಸಂಯೋಗವಾಗಿದೆ ಈ ಶುಭ ದಿನ ನಾವು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ದತ್ತಾತ್ರೇಯ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಬರೆದಿರುವುದು ದತ್ತಾತ್ರೇಯ ಗುರುಗಳ ಪರಮ ಭಕ್ತರಾದ ಕಾರ್ತವೀರ್ಯಾರ್ಜುನರು ಈ ಮಂತ್ರದಲ್ಲಿ ಬರೀ ಎರಡು ಸಾಲುಗಳಿದ್ದರೂ ಈ ಮಂತ್ರ ಅನೇಕ ಫಲಗಳನ್ನು ಕೊಡುತ್ತದೆ ಕೆಲವು ಫಲಗಳು ಹೀಗಿವೆ ಶಾಂತಿ ಪ್ರಾಪ್ತಿ ಪದ ಅಂದರೆ ಉತ್ತಮ ಸ್ಥಾನಮಾನ ದೊರೆಯುತ್ತದೆ ಕಾಮಿತ ಫಲ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಧನ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇಷ್ಟೇ ಅಲ್ಲದೆ ಅಖೇದ ಅಂದರೆ ದುಃಖವನ್ನು ಈ ಮಂತ್ರ ಪರಿಹರಿಸುತ್ತದೆ ಹಾಗಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಒಣಕೆಮ್ಮು ಹಲವಾರು ಜನರ ಸಮಸ್ಯೆ ಈ ಸಮಸ್ಯೆಯು ದೈನಂದಿನ ಚಟುವಟಿಕೆಯನ್ನು ಕುಂಠಿತಗೊಳಿಸುವುದು ಮಾತ್ರವಲ್ಲದೆ ರಾತ್ರಿಯ ಸಮಯದಲ್ಲಿ ನಿದ್ದೆಯನ್ನು ಕೂಡ ಬಾಧಿಸುತ್ತದೆ ನಿಮಗೆ ಈ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಬೆಳಿಗ್ಗೆ ಆಹಾರ ಸೇವಿಸುವ ಮೊದಲು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಒಂದು ಲೋಟ ಬಿಸಿ ನೀರು ತೆಗೆದುಕೊಂಡು ಅದಕ್ಕೆ ಅರ್ಧ ನಿಂಬೆಹಣ್ಣಿನ ರಸವನ್ನು ಸೇರಿಸಿ ನಂತರ ಈ ನೀರಿಗೆ ಒಂದು ಚಮಚ ಜೇನುತುಪ್ಪವನ್ನು ಹಾಕಿ ಕುಡಿಯಿರಿ ಒಣಕೆಮ್ಮು ವಾಸಿಯಾಗುವವರೆಗೆ ಈ ಮನೆ ಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಬಂಧುಗಳೇ ನೀವು ಚಾನೆಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ದತ್ತ ಗುರುವೇ ಶರಣು ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಶಾಂತಿಪದ ತವ ಪಾದಂ ನೌಮಿ ಸುಸೇವ್ಯಮೇದಂ ಸ್ವಾರ್ಥದ ಮಾಧ್ಯಮಿತ ಕಾಮಧನಂ ತಂ शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं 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 नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् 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 नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् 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 नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं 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 नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् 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 नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् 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 नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादम् नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं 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 नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदं स्वार्थदमाद्यमनन्तं हापितकामधनं तम् शान्तिपदं तव पादं नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तं हापितकामधनं तम्